द्वारा शांति सूक्त पठने विनियोग शून्य देवान् वृद्धान् गो ब्राह्मणान् नमस्कृत्य जो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्त्योषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः सामा शान्तिरेदेय मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव सर्वान् देवान् वृद्धान् गो ब्राह्मणान् नमस्कृत्य नेत्रो उदक स्पर्शाः डोळ्याला पाणी लावायचं गणपतीचं ध्यान करायचं मनामध्ये सुमुखस्य दंतस्य कपिलो गजकर्णकः लंबोदरस्य विकटो विघ्ननाशो गणाधिपः धूम्रकेतु गणाध्यक्षो भालचंद्रो गजाननः द्वादशेतानि नामानि ये पट्टे शून्यादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नस्तस्य न जायते